नमो नमः। मम नाम प्रियंका बारिक। अहं केन्द्रीयसंस्कृतविश्वविद्यालय श्री सदाशिवपरिसरे शिक्षाशास्त्र द्वितीयवर्षीय छात्रा अस्मि। अद्य मम चर्चायाः विषयः अस्ति पर्यावरणशिक्षणविधेय व्याख्यानविधिविषये अहं किञ्चित् वदामि। पर्यावरणशिक्षा पर्यावरणमाध्यमेन प्रदीयमान शिक्षा वर्तते। पर्यावरणविषयकनैकविषयस्य सम्बन्धितः वर्तते। अनेन कारणेन पर्यावरणशिक्षणे शिक्षकेन विधिना प्रयोग अवधानं दातव्यं वर्धते। तेषु विविधकार्यक्रमात् विविधातु रुचिः उत्पद्यते। पर्यावरणशिक्षायाः शिक्षणं विधिभिः क्रियते। यथाकालं बालकेभ्यः प्रत्यक्षरीत्या ज्ञानं प्राप्तः अवसरः प्रदेयः। शिक्षणविधिः शिक्षणस्य प्रकृष्टं साधनमस्ति, येन शिक्षकः स्वशिक्षणं प्रभावपूर्णं कर्तुं साहाय्यं प्राप्नोति। शिक्षणविधिः तादृशी युक्तिः अस्ति यया छात्राः क्रमिकरूपेण ज्ञानं प्राप्नुवन्ति। अनेन प्रकारेण तेषां चिन्तनशक्तेः विकासः जायते। वेलेन्स् महोदय अनुसारं शिक्षणविधिः शिक्षकेन सञ्चालिता सा क्रिया अस्ति यया छात्राः ज्ञानं प्राप्नुवन्ति। शिक्षणविधयः द्विविधं, पारम्परिकशिक्षणविधयः, आधुनिकशिक्षणविधयः। पारम्परिकशिक्षणविधे कथाविधि, पर्यावरणशिक्षणविधयः द्विविधं, पारम्परिकशिक्षणविधयः, आधुनिकशिक्षणविधयः। पारम्परिकशिक्षणविधे कथाविधि, समस्या समाधान विधि, व्याख्यान विधि जायते। आधुनिकविधयः यथा समस्या समाधान विधिः, वादविवाद विधि, आगमन निगमन विधि, प्रायोजन विधि, प्रायोगिक विधि इत्यादि। उद्देश्यानाम् आधारेण पर्यावरणशिक्षणविधीनां वर्गीकरणम् एवं क्रियते। पर्यावरणशिक्षणविधे त्रिविधं, यथा प्रथमं ज्ञानात्मक, द्वितीय भावात्मक, तृतीय क्रियात्मक। ज्ञानात्मकविधे भाषणविधि, समस्या समाधान विधि। भावात्मकविधे कथाविधि, अभिनयविधि जायते। क्रियात्मक उद्देश्ये प्रायोगिकविधि, प्रयोजनविधि जायते। व्याख्यानविधि वि आङ् उपसर्ग पूर्वक क्ष्या धातु ल्युट् प्रत्ययान्ते व्याख्यान शब्द निष्पन्न। व्याख्यानम् आङ्ग्लभाषायां लेक्चर् इति शब्दस्य भाषान्तरः वर्तते। लेक्चर् इति शब्दः लाटिन् भाषाया लेक्टार् शब्दात् आगच्छति, यस्य अर्थः उच्चस्वरेण पठनम्। अस्मिन् विधौ शिक्षकः प्रमुखः भूमिका वर्तते। व्याख्याने छात्राः मौनेन शृण्वन्ति, अतः ते सक्रियाः नैव भवन्ति। अत्र छात्राः शिक्षकस्य व्याख्यानम् अवधानेन शृण्वन्ति, ध्यानेन शृण्वन्ति, स्व उत्तरपुस्तिकानां च मुख्यबिन्दून् लिखन्ति। व्याख्यानविधौ शिक्षकः विषयवस्तुना सम्बन्धितः तथ्यान्, नियमान्, सिद्धान्तान् च मौखिकरीत्या प्रबोधयति। अयं शिक्षणस्य सरलं विधिः अस्ति। व्याख्यानविधिः शिक्षणविधेः सरलं विधिः अस्ति। अस्मिन् छात्रसमूहे शिक्षणं कर्तुं शक्यते। व्याख्यानविधेः गुणाः। अनेन विधिना छात्राणां विषयं प्रति ध्यानाकर्षणं साहाय्यं करोति। अनेन छात्राणाम् अधिगमकाठिन्यस्य निवारणं सरलरूपेण कर्तुं शक्यते। व्याख्यानविधेन
क्लिष्टशब्दानां स्पष्टीकरणं सम्भवति। व्याख्यानविधिः दोषः। इयं पद्धतिः केवलं श्रवणेन्द्रियम् उपयोगं करोति। तत्कारणेन अन्य इन्द्रियाणां विकासः अवरुद्धो भवति। अयं विधिः वैयक्तिकभिन्नतायाः सिद्धान्तम् अनुसरति। लघुकक्षासु अयं विधिः उपयोगी वर्तते। नमो नमः। धन्यवादः।